धार्मिक ग्रंथ या यूट्यूब चॅनलमध्ये आपणा सर्वांचं स्वागत आहे आजच्या व्हिडिओमध्ये आपण श्रीमद्भगवद्गीतेतील सांख्ययोग नावाचा दुसरा अध्याय त्याचं वाचन करणार आहोत ओम श्री परमात्मने नमहा। भगवत गीता अथ द्वितीयोऽध्यायः सञ्जय उवाच तं तथा कृपयाविष्टमश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं मुवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकशमलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्य मकीर्तिकरमर्जुन क्लैव्यम् आस्मगमपार्थ नैतत्त्वय्युपपद्यते क्षुद्रम् हृदय दौर्बल्यम् त्यक्तो तिष्ठ परन्तप अर्जुन उवाच कथम् भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन प्रतियोत्स्यामि पूजार्हा वरिसूदन गुरून हत्वा हि महानुभावान् श्रेयो भोक्तुम् भैक्षमपीह लोके हत्वार्थकामांस्तु गुरूनि हैव भुञ्जीय भोगान् रुधिरप्रदिग्धा न गरियो। यद्वाजयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस्तेऽव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभाव पृच्छामि त्वां धर्मसम्मूढचेताः यत्श्रेयस्यान्निश्चितं ब्रूहि तन्मे शी हम शादीमं त्वं प्रपन्नं नहि प्रपश्यामि मम पनुद्या यच्छोकमुच्छोषणम इंद्रियानां अवाप्य भूमा वशपत्न मृद्धम राज्यं सुरानामपि चाधिपत्यं संजय वाच एवमुक्त्वा ऋषिकेशं गुड़ाकेश तप नोत्सै गोविंद मुक्ति तूषि बुूव तमुवाच ऋषिकेश प्रहस भारत सनभ्ये विषीदंत वच श्री भगवाच अशोचानशोचस्व भाषसे गतासु न गतासुश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र नमुह्यति मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तां भारत यं व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित्कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्य भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं येन अजमव्ययं कथं स पुरुष पार्थकङ्घातयतिहन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा न्यन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योयमदाह्योऽयमक्लेद्यो मक्लेद्यो एव च नित्यः सर्वगतस्थानो रचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयमविकार्योऽयमुच्यते तस्मादेवं विधि त्वैनं नानुशोचितुमर्हसि अथ च नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं मृतस्य च तस्मादपरिहारेऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवनाम् आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चैनमन्यशृणोति श्रुत्वा प्येन वेद न चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष न विकम्पितुमर्हसि धर्म्याद्धयुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमे दृशम् अथ चेत् त्वमिमं धर्म्यं न करिष्यसि ततस्व धर्मं कीर्तिं च हित्वा पापं वाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति भयाद्रनादुपरतम मौंस्यंते महारथाच बहुम भूवा या लाघव अवाच्यवादांश बहूं वदिशंति तवाहिता निंदव सामर्थ्यम तथो दुखतर नु हतो वा प्राप्स्यसी स्वर्गम वा भोक्ष्यसे महिम तस्मादुत्तिष्ठ कौंतेय युद्धाय कृतनिश्चयः निश्चय सुख दुखे समे कृत्वा लाभा लाभौ ततो युद्धाय युज्जस्व नैवं पापम वाप्स्यसि एषा संखे भीहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्म प्रहास्यसि प्रहासी नेहामनाशोस्ती प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धि रेकेह कुरु नंदन बहुशाखायनंताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरतापार्थ नान्यदस्तीति वादिनः कामात्मान स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसाम् व्यवसायात्मिका बुद्धिस् समाधौ न विधीयते त्रैगुण्यविषया वेदा निःस्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर् मा ते सङ्गोऽस्त्वकर्मणि योगस्थ कुरु कर्माणि सङ्गम् त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते दुरेण ह्यवरं कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमनविच्छ कृपना फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगकर्मसु कौशलम् कर्मजं कर्म बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधिक्किम् प्रभासेत किमासीत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टस्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनास् सुखेषु विगतस्पृहः वितरागभयक्रोधस्थितधिर्मुनिरुच्यते यः सर्वत्रानभिस्नेहस्तत्तत्प्राप्य शुभाशुभम् नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायम् कुरुमोङ्गानिव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्तासीत मत्परः वशे हि अस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान पुंस संगस्ते शुपजायते संगात संजायते कामक कामात क्रोधो भी क्रोधात भवति सम्मोहस सम्मोहात स्मृति विभ्रमहा स्मृति भ्रमशात बुद्धिनाशो बुद्धिनाशात प्रणश्यति रागद्वेष वियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचैतसो ह्याशुक् बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्ति प्रशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागरति संयमी यस्यां जागरति भूतानि सा निशा पश्यतो मुनेः आपूर्यमानमचलप्रतिष्ठं समुद्रमापप्रविशन्ति यद्वत् तद्वत् प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारस् सशान्तिमधिगच्छति एषा ब्राह्मी स्थितिपार्थ पार्थ नयनाम् प्राप्य विमुयहति स्थित्वा श्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति हरिः ॐ तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः श्रीकृष्णार्पणमस्तु श्रीगुरुचरणारविदार्पणमस्तु हरिविठ्ठल श्रीज्ञानदेव तुकारां पण्ढरिनाथ भगवान् की जय मौलिक ज्ञानीश्वर महाराज की जय गुरु तुकार महाराज की जय सदगुरु जोग महाराज की जय सब संतन की जय